श्रीकृष्णपरब्रह्मणे नमः। ॐ श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता पञ्चदशोऽध्यायः। पञ्चदशोऽध्यायः। पुरुषोत्तमयोगः। पुरुषोत्तमयोगः। श्रीभगवानुवाच श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् ऊर्ध्वमूलमधः शाखम् अश्वत्थम् प्राहुरव्ययम् अश्वत्थम् प्राहुरव्ययम् छन्दांसि यस्य पर्णानि छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् यस्तं वेद स वेदवित् ऊर्ध्वमूलमधः शाखमश्वत्थम् प्राहुरव्ययम् ऊर्ध्वमूलमधः शाखमश्वत्थम् प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् ऊर्ध्वमूलमधः शाखमश्वत्थम् प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् ऊर्ध्वमूलमधः शाखमश्वत्थम् प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वम् प्रसृतास्तस्य शाखा अधश्चोर्ध्वम् प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके कर्मानुबन्धीनि मनुष्यलोके अधश्चोर्ध्वम् प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्चोर्ध्वम् प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके